नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र अश्वती आदौ प्रमुखाः वार्ताः। दहलीस्थ संसदसभायां नाटकीय रङ्गाणि। लेफ्टिनेण्ट् गवर्नरस्य प्रभाषणं प्रतिरुध्य एएपी जनप्रतिनिधयः विपक्षदलनेता अतिश्या साकं 15 जनप्रतिनिधेः कृते सस्पेन्शन्। पूर्व सर्वकारस्य क्रमराहित्ये सीएजी प्रत्यावेदनपत्रिकां पुरस्ताप्य मुख्यमन्त्री रेखा गुप्ता। आशाकर्मकराणां प्रतिषेधाचरणम् अधिक्षिप्य एम्.वी. गोविन्दन् पृष्टो अराजकविभागमिति आक्षेपः। प्रतिक्षेत्र जनान् कश्चन विभागः उपाधिवत् उपयोगं करोति इति CPM राज्यकार्यदर्शी। आशाकर्मकराणां समीपं त्वरितरीत्या उद्योगं प्रवेष्टुं शासनं दत्त्वा NHM स्टेट् मिशन् डैरेक्टर्। केरळराज्याय उष्णतरङ्गसूचना। कासरगोड कण्णूर जनपदे अद्य श्वः अपि उष्णतरङ्गसाध्यता। कश्चन स्थानेषु 4 डिग्री सेल्सियस् पर्यन्तमपि उष्णसाध्यता वर्धितुं साहचर्यं भवति इति पारिस्थितिकविभागः। चैम्पियन्स् ट्रोफी क्रिकेट क्रीडायाम् अद्य ऑस्ट्रेलिया दक्षिणाफ्रिका स्पर्धा प्रचलति। दलद्वयस्यापि क्रीडाङ्गण अवतरणं द्वितीयजयलक्ष्यं कृत्वा भवति। स्पर्धः रावलपिण्डी स्थाने। वार्ताः विस्तरेण। യുക്രൈൻ സംഘർഷഘടനായാं റഷ്യാം ആനുകൂല്യ അമേരിക്ക। യൂറോപ്യൻ രാഷ്ട്രാणां पक्षात् अवतारित रष्या राष्ट्रस्य യുക്രൈൻ अधिनिवेशविरुद्ध दृढनिर्णयं US वियोजितः। पश्चात् रष्या राष्ट्रेण साकं विमर्शवाचं विना निदेशं स्वीकरणीयमिति अमेरिका व्यक्तयति स्म। ब्रिटेन्, फ्रान्स् एवं 5 राष्ट्राणि निदेशग्रहणस्य मतदानप्रक्रमं वियोजितवन्तः। एतत् सम्बन्धि विशदांशान् प्रति UN सेक्यूरिटी कौन्सिल मेलने दशसमधिदानं प्राप्य अमेरिकायाः प्रमेयं विजयं प्राप्नोत। ब्रिटेन्, फ्रान्स्, डेन्मार्क्, ग्रीस्, स्लोवेनिया इत्यादि राष्ट्राणि अपि निर्वाचनात् दूरं गतवन्तः आसन्। अनेन विपरीतस्थितिं विना अनुकूलित दशसमधिदानं प्राप्य प्रमेयं कौन्सिल मेलने विजयं प्राप्नोत। रष्यायाः विमर्शनं विना युद्धस्य दोषकथनं करणीयम् इति निर्णयः अमेरिकाराष्ट्रेण सेक्यूरिटी कौन्सिल प्रमेये स्वीकृतम् आसीत्। UN सभायां पूर्वं रष्यां विरुध्य कृत यूरोपियन् राष्ट्राणां प्रमेयं विरुध्य अमेरिकया सम्मतिदानं कृतम् आसीत्। रष्यायाः യുക്രൈൻ देशस्थ अधिनिवेशस्य आरोपणं क्रियमाण प्रमेयम् एव अमेरिकया तिरस्कृतम्। 93 सम्मतिदानं प्राप्य प्रमेयमिदं UN പൊതുസഭാयां विजयं प्राप्नोत। 11 राष्ट्राणि विरुद्धचिन्तां प्राकटयत। 65 राष्ट्राणि निर्वाचनात् दूरं गतवन्तः च। ट्रम्प अधिकारं प्राप्य യുക്രൈൻ युद्धविषये गौरवयुक्तं परिवर्तनम् अमेरिकया भागात् अभवत्। केषुचित् विषयेषु निर्वाचनात् दूरगमनं विरुध्य निर्वाचनस्य भागम् अभवत्। पूर्वं यूरोपीय राष्ट्राणाम् अनुकूलं स्वीकृत अमेरिका ट्रम्पस्य अधिकारप्राप्तेः परं रष्यायाः अनुकूलनिर्णयं स्वीकृतमस्ति। गतदिने फ्रान्स्, ब्रिटन् च യുക്രൈൻ युद्धसमापनाय किमपि न कृतम् इति ट्रम्प अवोचत्। युद्धस्य परिपूर्णसमाप्त्यर्थं सौदी अरेबियायां प्रवृत्तमेलनेषु अपि യുക്രൈനस्य भागभागित्वं न आसीत्। तेन सह मे मासस्य 9 दिनाङ्के अमेरिका राष्ट्रपति ट्रम्प रष्यायां सन्दर्शनं करिष्यति च। राष्ट्रान्तरीयवार्तादलं जनम्। യുക്രൈൻ റഷ്യ ഭൂശുണ്ഡി പ്രയോഗസ്ഥഗനെ अन्तिमनिर्धारण सप्ताहपरितौ वास्तविकं भविष्यति इति डोनाल्ड ट्रम्प യുക്രൈൻ राष्ट्रस्य सुरक्षां सुदृढं कृत्वा एव भूशुण्डि प्रयोगस्थगने निर्धारण कल्पनीया इति अमेरिकन् राष्ट्रपतिना साकं प्रवृत्ते मेलने इमानुवेल् मैक्रोन् च सुमतं व्यक्तयति स्म। യുക്രൈൻ राष्ट्रे शान्तिस्थापनादायित्वं यूरोपियन् राष्ट्राणां च भविष्यति इति नेताद्वयं व्यक्तयति स्म। യുക്രൈൻ युद्धस्य तृतीयवार्षिकदिने ह्यः इमानुवेल् मैक्रोन् ट्रम्प च वैट् हौस् स्थाने मेलनम् अकरोत्। आगामि सप्ताहेषु भूशुण्डिप्रयोगस्य समाप्तिः याथार्थ्यं भवति इति इमानुवेल् मैक्रोन् इत्यनेन साकं मेलनं कृत्वा ट्रम्प अवोचत्। तेन सह യുക്രൈൻ देशे समाधानस्य पुनഃस्थापनं यूरोपीय राष्ट्राणां बाध्यता अपि भवति इति अमेरिकायाः राष्ट्रपति ट्रम्प अवोचत्। യുക്രൈൻ राष्ट्रस्य सुरक्षा परमाधिकारं च स्थापयित्वा भवेत् धारणा इति फ्रान्स् राष्ट्रस्य निर्णयः। मेलनात् परं संयुक्तप्रस्तावनायां मैक्रोन् आवर्तनेन अवोचत्। यूरोपीय राष्ट्राणां नेतारः जस्टिन् ट्रूडो च ह्यः कीवल् स्थानं प्राप्य യുക്രൈൻ देशाय सहायं प्रख्यापितवन्तः आसन्। आगामि सप्ताहे ब्रिटिश् प्रधानमन्त्री कीर् स्टार्मर् डोनाल्ड ट्रम्पेन साकं चर्चां करिष्यति। ब्रिटिश् प्रधानमन्त्रिणः मेलने യുക്രൈൻ विषयं चर्चा भविष्यति।
രാഷ്ട്രാന്തരീയ വാർത്താദളം ജനം. उत्तरप्रदेशस्थ प्रयागराजस्थाने प्रवृत्तमहाकुम्भमेळा पर्वाचरणाय श्वः प्रौढोज्जल परिसमाप्तिः भविष्यति. श्वः भविष्यमाणा महाशिवरात्रि अमृतस्नानाय तीर्थाटकप्रवाहमेव अनुभवति. एतावता 64 भक्ताः नगरीं प्रविष्टवन्तः इत्येव गणना. समये एव दक्षिणपक्षविभागस्य वियोजनं विगणय्य हिमाचलप्रदेश मुख्यमन्त्री सुखविन्दर सिंह सुखु सपरिवारमेव महाकुम्भमेळा निमित्तं भागं गृहीतवान्. NDRF सेनाजनानां विन्यसेन सुरक्षाप्रक्रमाः अपि सुशक्तं भवति. मुख्यमन्त्री योगी आदित्यनाथजी अपि प्रयागराजस्थस्थितिगतयः तत्समयं वीक्ष्यमाणः भवति. वार्ता संस्कृतमत्र सम्पद्यते. अग्रिमवार्ता संस्कृतं श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनं tv.com सन्दृश्यतां. शुभं भूयात्.